पुण्यश्रवणकीर्तन तुयमानोनुगैर्गोपै सागरजो भद्रमा व्रजद तं घोरचक्षुजश्चोरितकुन्तलवद्वर्ह वन्यप्रसन्नर्चिरे क्षणचारुहासम वेणुं कुणन्तमनुगैरनीगितकीर्तिं गोप्यदृक्षितदृशो विगमन समेता पीत्वा मुकुन्दसुखसारगमक्षिभृङ्गै तापं जोर्विराजं व्रजयोषितान्हि तत्सत्कृतिं समिदगम्य व्यसगोष्ठं सव्रीडा सविनयं यदपाङ्गमोक्ष्यम तयोर्यशोदारोहिण्यौ पुत्रय पुत्रवत्सले यथा काम यथा कालं वेतं परमाशिषः गत्वा दानश्रम तत्र मज्जनो मन्दनादिभिः चेतस निविदर्व्यसर्व सर्वे शरीरान्ति कुरुद्वः वीक्षतान् वै तथा भूतान् कृष्णो सुरेश्वर ईक्षया मृतवर्ष्ण्या सनाथं समजीवयत ते सम्प्रतिस्तस्मृतय समुत्थाय जलान्तिकाद प्रेक्षितं कृत्वा विसंभवे तस्य पुनरुत्थानमात्मनः। हरि ओं तत्सद। श्रीकृष्ण गोविन्द हरे मुरारे। हे नाथ नारायण वासुदेव अनन्त वैकुण्ठ मुकुन्द कृष्ण गोविन्द दामोदर। भगवानको। अब हामी नित्य पूजामा सरिक हौँ सबैजना। जल, अर्घ, पञ्चामृत लगायत पूजनको सामान सबै साथमा लिएर सबैजना उपस्थित रहनुहोला। नमः। सबैजनालाई कर्मपात्रको जल अभिषेक। एकछिन दया तल के गर्नु? मङ्गलमूर्तये नमः, मङ्गलमूर्तये नमः, मङ्गलमूर्तये नमः। हरिः ॐ। स्वस्ति न इन्द्रो वृद्धश्रवाः, स्वस्ति नः पूषा विश्ववेदाः, स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः, स्वस्ति नो बृहस्पतिर्दधातु। मङ्गलमूर्तये नमः।